तां त्रैलोक्यकुटुम्बनीं सर्वदां वन्दे मुकुन्दप्रियाम् ये च विद्महे विष्णुपत्नी च धीमहि तन्नो लक्ष्मी प्रचोदयात् प्रातरिन्द्रगं भवामहे प्रातर्भगं भूषणं ब्रह्मणस्पतिं प्रातस्वामं प्रातर्जितं भगमुग्रगं हुमेव वयं भूत्रपदतेर्यो विधत्ता नित्यं भगं भक्षेत्या जनयगोभिरस्वे भवेहां समध्वरायोषधो नमन्तदिक्रामे वसुदेवरथविवास्वाम् आवहन्तो अस्वावधेर्गोमधेर्नपुषासो वेदवते स्वरमुच्छन्दो भद्राः मृदन्वहाना विश्वरप्रवीणा योऽयं स्वस्तिभिः सदा नः यो माग्ने भाग्यनगं छन्दमता भागं जिगीर्णति अभागमग्ने दङ्गरमामग्ने भागिनं गुरु भाग्यदेवतायै नमः यावरुणो ध्रुवं देवो बृहस्पतिः रात्रं धारयतां ध्रुवं पर्वदेवाभिजाजलिः इन्द्रियवेह ध्रुवसृष्टां इह रात्रमुधारयाम् अप्रदत्तप्रदन्यदः अदरे चन्द्रशत्रवः इन्द्रेमवर्त्रः दिष्टाम् मुहूर्तोऽस्तु ॐ शान्ति शान्ति शान्तिः भद्रं कर्णे नमस्ते गणपतये प्रत्यक्षं यत्त्वमसि त्वमेव केवलं हर्तासि त्वमेव केवलं हर्तासि त्वमेव केवलं हर्तासि कल्पितं ब्रह्मासि त्वं साक्षादात्मासि नित्यं ऋतं वच्मि सत्यं वच्मि अवब्रह्माम् अवभक्तारम् अवश्रोतारम् अवधातारम् अवधातारम् अवानोदानमवशिष्यम् तादे आर्तादे अवपश्चात्तादे अवोत्तरात्तादे अवदोर्ध्वात्तादे अवाधरात्तादे सर्वदो मां पाहि पाहि लमन्तादे त्वं वाङ्मयः त्वमानन्दमनस्तं ब्रह्ममयः त्वं सच्चिदानन्दाद्रियोऽसि त्वं प्रत्यक्षं ब्रह्मासि त्वं ज्ञानमयो विज्ञानमयोऽसि सर्वं जगदिदं सर्वो जायते सर्वं जगदिदं तद्वद्गच्छते सर्वं जगदिदं दैवमेष्यति सर्वं जगदिदं द्वयप्रत्येते त्वं भूमिरापो नलो निलो नभः चत्वारि भागपरितापदानि त्वं गुणत्रयाधीतः त्वं देहत्रयाधीतः त्वं कालत्रयाधीतः त्वं मूलाधारे चिरोजनित्यं त्वं सद्यत्रयात्मकः त्वां योजनोऽध्यायन्ति नित्यं त्वं ब्रह्मास्त्वं विष्णुस्त्वं रुद्रस्त्वमिन्द्रस्त्वमग्नस्त्वं वायुस्त्वं सूर्यस्त्वं चन्द्रमास्त्वं ब्रह्मवो भवस्सुधरो गणाधीन्दोरमज्जारिणवन्नाधीन्ददनन्तरं परस्वारपरतरः अर्धेन्द्रसिधं कालेन रुद्धं वेदगमनस्वरूपं सदारप्रोरूपम् अगारो मध्यमरूपम् अनज्वारज्वान्तरूपम् इन्दुरुत्तररूपम् नादसन्धानम् सगम्भिदा सन्धिः श्रीवागमेश विद्या जनकऋषिः ऋजुर्गायत्री छन्दः श्रीमहागणपतिर्देवता ॐ गणपतये नमः एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्ती प्रचोदयात् एकदन्तन्दरहस्तं वासमङ्कुशधारिणम् अभयं वरदं हस्ते विद्यानं वो जगद्भयं
रक्तं लम्भोदरं शूर्पकं रक्तवासदं रक्तगन्धानिरुक्ताङ्गं रक्तवद्भेषवोदितं भद्रारवन्दिनं देवं जगत्कारणमुद्गतम् आविर्भूतं यो भृगवे गुरुरात्परं वेदन्धारितजनित्यं सयोगी योगिनां वरः नमो व्राजपदये नमो गणपतये नमः प्रमथपतये नमस्ते हस्तलम्भोदराय एकदन्ताय विघ्नविनाशने शिवसुताय श्रीवरदमूर्तये नमो नमः। भरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेते सर्वविघ्नोपशान्तये ॐ भूः नमो पार्थ समस्त दुरित क्षयद्वार श्री परमेश्वर प्रीत्यर्थं तदेव लग्नं सुदिनं तदेव ताराबलं चंद्रबलं तदेव विद्याबलं दैवबलं तदेव लक्ष्मी पतेते अंगुरीगं स्मरामि करिष्यमाणस्य कर्मणः निर्विघ्नेन समाप्त्यर्थम् आदौ महागणपति पूजां करिष्ये आदौ महागणपति पूजां करिष्ये अपवुपस्मृत्या गणानाहं त्वा गणपतिं भवामहे कविं कवीनामुपमश्रवन्तरं ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पद आनशृण्वन्तो दिभिश्रेतसादनौ बोर्भवस्वरो अस्मिन् हरिद्रा बिंबे सुमुखं महागणपतिं विघ्नेश्वरं ध्यायामि विघ्नेश्वरं आवाहयामि विघ्नेश्वराय नमः। आसनार्थम् अक्षतान् समर्पयामि पादयोः पाद्यं समर्पयामि अर्घ्यं समर्पयामि आचमनीयं समर्पयामि बोर्भवस्तुभः स्नानं समर्पयामि अनन्तरम् आचमनीयं समर्पयामि वस्त्रार्थम् अक्षतान् समर्पयामि उपवीत आभरणार्थम् अक्षतान् समर्पयामि परिमल गन्धान् धारयामि हरिद्रा कुङ्कुमं समर्पयामि अक्षतान् समर्पयामि पुष्पमालिकां समर्पयामि पुष्पैः पूजयामि। ओम सुमुखाय नमः ओम एकदन्ताय नमः ओम कपिलाय नमः ओम गजकर्णकाय नमः ओम लंबोदराय नमः ओम विकटाय नमः ओम विघ्नराजाय नमः ओम विनायकाय नमः ओम धूमकेतवे नमः ओम गणाध्यक्षाय नमः ओम भालचंद्राय नमः ओम गजाननाय नमः ओम वक्रतुंडाय नमः ओम शूर्पकर्णाय नमः ओम हेरंभाय नमः ओम स्कंदपूर्वजाय नमः ओम महागणपतये नमः। नानाविध परिमल पत्रपुष्पाणि समर्पयामि। दशांगं कुंकुलोधूपं सुगंधं च सुमनोहरम् आग्रेयः सर्व देवानां धूपोऽयं प्रतिगृह्यतां। महागणपतये नमो नमः। धूपम् आग्रापयामि। साध्यं त्रिवृत्ति
संयुक्तं वह्निना योजितं मया गृहाण मंगलम दीपं त्रैलोक्य तिमिरावहं महागणपतये नमो नमः। दीपं दर्शयामि धूपदीपानन्तरम् आचमनीयं समर्पयामि। सत्यं दुर्तेन परिषिञ्जामि अमृतं भवतु अमृतः उपस्तरणमसि। ओम प्राणाय स्वाहा अपानाय स्वाहा ज्ञानाय स्वाहा उदानाय स्वाहा समानाय स्वाहा ब्रह्मणे स्वाहा। ब्रह्मणि में आत्मा अमृतत्वाय महागणपतये नमो नमः। नालिकेर खण्डद्वयं नानाविध फलानि च एतत् सर्वम् अमृतं महानैवेद्यं निवेदयामि। अनन्तरम् आचमनीयं समर्पयामि। बोद्धवस्तुवः पूगीफल समायुक्तं माहवल्ली जलेरुदं कर्पूर चूर्ण संयुक्तं ताम्बूलं प्रतिगृह्यतां। विघ्नेश्वराय नमः। कर्पूर ताम्बूलं समर्पयामि। ओम नमो प्रातपतये नमो गणपतये नमः प्रमथपतये नमस्ते स्वयंभोदराय एकदन्ताय विघ्नविनाशिने शिवसुताय श्रीवरदमूर्तये नमो नमः। महागणपतये नमो नमः। सर्वकार्येषु निर्विघ्नता सिद्ध्यर्थे कर्पूर नीराजनं दर्शयामि। आचमनीयं समर्पयामि। रक्षान धारयामि। वक्रतुंड महाकाय सूर्यकोटि समप्रभा निर्विघ्नं गुरु मे देवा। सर्वकार्येषु सर्वदा अगजानन भक्मार्गं गजाननम् अगर्निशम् अनेकदन्तं भक्तानां एकदन्तम् उपास्महे। कल्याणाद्भुत गात्राय कामितार्थ प्रदायने श्रीमते वेंकट निवासाय श्रीनिवासाय मंगलम सर्वमंगल मांगल्ये शिवे सर्वार्थ साधिके शरण्ये त्र्यंबके गौरी नारायणी नमोस्तुते। अपार करुणासिंधम ज्ञानदम शांतरूपिणं श्री चंद्रशेखर गुरुं वंदे प्रणमामि मुदान्वहं। महागणपतये नमो नमः। मम इष्टदेवताभ्यः कुलदेवताभ्यः नमो नमः। गुरुचरणाभ्यां नमो नमः। अनंतकोटि प्रार्थना प्रदक्षिण नमस्कारान् समर्पयामि। प्रार्थना अनया पूजया महागणपति प्रियता। शुक्लां भरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये। ओं भूः नमो पार्थ समस्त दुरित
क्षयद्वार श्री परमेश्वर प्रीत्यर्थम शुभे शोभने मुहूर्ते आद्य ब्रह्मणः द्वितीय परार्धे श्वेतवराह कल्पे वैवस्वत मन्वन्तरे अष्टाविंशति तमे कलियुगे प्रथमे पादे जम्बूद्वीपे भारतवर्षे भरतखण्डे मेरोः दक्षिणे पार्श्वे सकाब्दे अस्मिन् वर्तमाने व्यवहारिके प्रभवादि षष्टि संवत्सराणां मध्ये पराभव नाम संवत्सरे दक्षिणायने ग्रीष्म ऋतौ कटकमासे शुक्लपक्षे अद्य त्रयोदश्यां शुभतिथौ वासरः इंदुवासरे युक्तायां मूला नक्षत्र युक्तायां शुभनक्षत्र शुभयोग शुभकरण एवं गुण सकल विशेषेण विशिष्टायां अस्यां वर्तमानायां त्रयोदश्यां शुभतिथौ श्री परमेश्वर प्रीत्यर्थम विशेषतः भारद्वाज गोत्र उद्भवस्य श्रविट्टा नक्षत्रे मकर रासौ जातस्य पंजाबकेश शर्मणः रेवती नक्षत्रे मीन रासौ जातायाः पद्मा नाम्याः रेवती नक्षत्रे अभभरणी नक्षत्रे मेषरासौ जातस्य वेंकटराम शर्मणः पुनर्वसु नक्षत्रे मिथुन रासौ जातायाः शुभलक्ष्मी नाम्याः पूर्वफल्गुनी नक्षत्रे सिंहरासौ जातस्य अरुणाचल शर्मणः अनुराधा नक्षत्रे वृश्चिक रासौ जातायाः श्री सौम्या नाम्याः उत्तिरप्रोष्ठपदा नक्षत्रे मीन रासौ जातस्य पंचनदीश्वर शर्मणः कृत्तिका नक्षत्रे मेषरासौ जातस्य विश्वनाथ शर्मणः स्वाति नक्षत्रे तुला रासौ जातायाः सीतालक्ष्मी नाम्याः सतभिषक नक्षत्रे कुंभरासौ जातस्य वेंकटराम शर्मणः उत्तरफल्गुनी नक्षत्रे कन्या रासौ जातस्य कार्तिकेय शर्मणः रेवती नक्षत्रे मीन रासौ जातायाः आनंदी नाम्याः कौशिक गोत्र उद्भवस्य अश्वती नक्षत्रे मेष रासौ जातायाः राजलक्ष्मी नाम्याः विशाखा नक्षत्रे वृश्चिक रासौ जातस्य गोपालकृष्ण शर्मणः आश्लेष नक्षत्रे कटक रासौ जातायाः सुकन्या नाम्याः मृगशिरो नक्षत्रे मिथुन रासौ जातस्य शेषाद्रि शर्मणः श्रवण नक्षत्रे मकर रासौ जातायाः पद्मावती नाम्याः चित्रा नक्षत्रे तुला रासौ जातस्य राघवेंद्र शर्मणः स्वाति नक्षत्रे तुला रासौ जातायाः लक्ष्मी कामाक्षी नाम्याः उत्तिरप्रोष्ठपदा नक्षत्रे मीन रासौ जातायाः अनुषा कामाक्षी नाम्याः काश्यप गोत्र उद्भवस्य मृगशिरो नक्षत्रे मिथुन रासौ जातायाः कल्याणी नाम्याः पुष्य नक्षत्रे कटक रासौ जातस्य गणपति राजा शर्मणः अश्वती नक्षत्रे मेष रासौ जातायाः श्यामला नाम्याः पूर्व फल्गुनी नक्षत्रे धनुर्रासौ जातानाम् अरुण फैब्रिकेटर्स नामांकितस्य पुष्य नक्षत्रे कटक रासौ जातस्य जातानाम् अरुणिक्सलो अरुणिक्स अर्बन इंफ्रास्ट्रक्चर नामांकितस्य स्वाति नक्षत्रे
तुला रासौ जातानां अरुण्यक्षलो होम प्राइवेट लिमिटेड नामांकितस्य पूर्वाषाढ़ा नक्षत्रे धनुर्रासौ जातानां अरुण्यक्षलो कंस्ट्रक्शन एलएलबी नामांकितस्य आश्लेषा नक्षत्रे कडकरासौ जातानां अरुण्यक्षलो काम्बक होम्स प्राइवेट लिमिटेड नामांकितस्य मूला नक्षत्रे धनुर्रासौ जातानां जीवा नामांकितस्य हस्तनक्षत्रे कन्यारासौ जातानां प्रमाणम् इंद्रप्रक्षक प्राइवेट लिमिटेड नामांकितस्य अनुराधा नक्षत्रे धनुर्रासौ वृश्चिकरासौ जातानां टेम्पल ग्रीन रेसिडेंट नामांकितस्य अस्य सर्वेषां शिवा नामांकितस्य सर्वेषां गृह निवासीनां सर्वेषां सहकुटुम्बानां नामांकितस्य अस्मिन् नूतन ग्रह स्थलस्य सर्वेषां सहकुटुम्बानां क्षेमस्थैर्य धैर्य वीर्य विजय अभय आयुः आरोग्य ऐश्वर्यानाम् अभिवृद्ध्यर्थं धर्मार्थ काम मोक्ष चतुर्विध फल पुरुषार्थ सिद्ध्यर्थम इष्ट काम्यार्थ सिद्ध्यर्थम समस्त मंगल अवाप्त्यर्थम समस्त दुरिदोप शांत्यर्थम अस्मिन् नूतन ग्रह आरंभ दिने सर्व संकटकर निवृत्त्यर्थम सर्व कार्येषु विजयत्व प्राप्त्यर्थम मम व्यापार विषये प्रतिबंधक दोष निवृत्त्यर्थम सर्व आनुकूल्यता सिद्ध्यर्थम अस्मिन् स्थलस्य सकलविध दोषाणां बाधानां निवृत्त्यर्थम अस्मिन् नूतन स्थलस्य अष्टलक्ष्मी नित्य निवास सिद्ध्यर्थम अष्ट ऐश्वर्य प्राप्त्यर्थम धन कनक वस्तु वाहनादि सकलविध क्षेम अभिवृद्ध्यर्थम भूमि नीला समेत महाविष्णु प्रीत्यर्थम प्रसाद सिद्ध्यर्थम आदित्यादि नवग्रह देवतानां प्रीत्यर्थम प्रसाद सिद्ध्यर्थम ये तेषां प्रसादेन च सहकुटुम्बस्य सर्वेषां सर्वाभीष्ट सिद्ध्यर्थम अद्य दिन महावास्तु पूजां करिष्ये अद्य दिन भूमि नीला समेत महाविष्णु पूजाराधनं करिष्ये नवग्रह आराधनं करिष्ये महागणपतये नमो नमः समस्त उपचारान् समर्पयामि अगजानन पद्मार्गं गजाननम् अगर्निशम् अनेकदन्तं भक्तानाम् एकदन्तम् उपास्महे अस्मात् हरिद्र बिम्बात् विघ्नेश्वरं यथासुतं यथास्थानं प्रतिष्ठापयामि शोभनार्थे क्षेमाय पुनरागमनाय च सरदा वरुणोऽधिराजः नक्षत्रानागं धरभिजग्मजिष्टः तौ देवेभ्यः कृणुतो दीर्घमायुः गणपति प्रसाद सिद्धिरस्तु ஆமாம் ஆமாம்
ब्रह्मजिज्ञानं प्रथमं पुरस्तात् विषीमतस्वरजो वेन आवः समुद्रियापमासविष्ठा सदस्यो निमदस्य विवः नागे सवर्णपयत्परं दमृता वेनन्दोद्भजक्षदद्वा हिरण्यपक्षं वर्णसरोदैरवसरोनादवनं हरण्यम् आप्याय सुरमेजदेवसरस्वामविट्टयं भवाभारस्सदङ्गते यो रुद्रो अग्नो यो अप्सयवोढते यो रुद्रो विश्वाभवनापवेशदस्मै रुद्राय नमोऽस्तु इदं विष्णुर्विचक्रमे त्रेधानदते पदं समूढमस्य भागं फले इन्द्रं विश्वावेपदान् समुद्रविजलङ्गिरः रथेदमं रथीनां राजानागं सत्पदिं पदिं भोर्भवस्सुवः आपो वायुजगं सर्वं विश्वाभूतान्यावप्राणावा आवपदवापोर्णमापोर्णमापसम्राडापो विराडाप छन्दागस्याभोज्योतिगस्याभोजोगस्याप सत्यभावसर्वा देवता आपो भोर्भवस्वपरापवोम् अवप्रणयते निर्भावा आपः निर्धामेवारब्धप्रणयभृदते अवप्रणयते यज्ञो वा आपः यज्ञमेवारब्धप्रणयभृदते अवप्रणयते वज्रो वा आपः वज्रमेवाभ्यादुर्भद्रप्रणयभृदते अवप्रणयते आभावे रक्षाग्निः रक्षसामुपहत्ये अवप्रणयते आपो वै देवानां प्रियन्दामां देवानामेव प्रियन्दामप्रणयभृदते अवप्रणयते आपो वै सर्वा देवताः देवतामेवारब्धप्रणयभृदते अवप्रणयते आपो वै शान्ताः शान्ताभिरेवास्य अच्छत्रेण पवित्रेण सूर्यसरस्वतिः श्रीरत्नानुदाशेष्वाल्सविताभगः सम्भागं चित्रमेमहे ऊर्ध्वाग्रे राक्षसान् दोरान् सिन्धिकर्मविघातिनात् वामर्पयामि कुम्भेऽस्मिन् साफल्यं गुरुकर्मणे वृक्षराजमद्भुताः शाकाया पल्लवत्युजाः युष्मान् कुम्भे वर्पयामि सर्वदोषाबलत्र नारिकेलमद्भुतप्रणेतारदं विदा दशयादृशं सर्वं भावं वेदान्तरानुदा धनुरेतपुत्रा धनुरस्तीर्थानुदाहृदाः पूजार्थं दुर्दक्षयकारकाः मया कामवस्त्राजगे तत्रायामि ब्रह्मणा वन्दमानसराधा तेनमानाभिर्भे हेनमानावर्णेगवादुरजगं दमानाय प्रमोदे पादहस्ताय धीमहि तन्नो वरुणः प्रचोदयात् सकलतीर्थाधिपतिं श्रीवरुणं ध्यायामि वर्णम् आवाहयामि सकलाराधनैः स्ववर्जिताम् नारायणाय विद्महे वासुदेवाय धीमहि तन्नो विष्णुः प्रचोदयात् महादेव्यै च विद्महे विष्णुपत्न्यै च धीमहि तन्नो लक्ष्मी प्रचोदयात् अस्मिन् कुम्भे भूमिनीलासमेत श्री महाविष्णुं ध्यायामि महाविष्णुम् आवाहयामि रूपाय विद्महे भूमिपुत्राय धीमहि तन्नो वास्तु प्रचोदयात् वास्तुपुरुषां यमग्रहं रक्ष सर्वशत्रोच्छाडयोच्छाडयां सकलसौभाग्य आरोग्यं देहि देहि तापय तापयां वं वं वास्तुपुरुषां नमो रुद्राय वास्तोस्पतये नमः नमो वास्तव्याय च वास्तुपाय च रूपाय विद्महे भूमिपुत्राय धीमहि तन्नो वास्तु प्रचोदयात् नमस्तुभ्यं धर्मकामफलप्रदाने आयुरारोग्यमैश्वर्यं प्रियं बुद्धिं च वर्धया महावास्तुपुरुषं ध्यायामि आवास्तुपुरुषम् आवाहयामि नवदशा वर्तमानो निवेशेन्नवदं वर्गञ्जारिणिजेन देवो याति पवना विभस्यन्ने अग्निन्दोतं वृणीमहे होदारं विश्ववेदसम् अस्य यज्ञस्य सत्कृतोः येषामीशे पशुपतिः पशूनां विवर्षदा मृगद्विपदाः विश्वे दोयं यज्ञं भागमेतराजस्वोषा गमानस्वन्दो प्रत्यभिदेवता सहितम् आदित्यग्रहं ध्यायामि
आदित्यग्रहवाहयामि पूजयामि मूर्धादपद्पदः पृथिव्या अयम् अपागं वेदागं जगन्वदे सोनापतिपवानक्षरानिवेशने यच्छानः सर्वदा प्रदाः क्षेत्रसपदिना भजगं विधेने विजयापदे नावस्वं बोधयद्वानुना विराधुन्दे प्रत्यदेवता सहितम् अंगारगर्हं ध्यायामि आवाहयामि स्थापयामि पूजयामि प्रभशुक्राय भावे भरद्वगं हव्यमलिङ्गाग्रहेशबोधम् यो देव्यानिवारिधातुरोगशन्तरविश्वानविद्मनाजिगाति इन्द्राणि वासुनारसु सुपत्नी भावस्रवम् नश्यस्याभरं जलधरधापरदेवतिः इन्द्रं वो विश्वदस्परि हवामहे जनेभ्यः अस्माकमस्तु केवलः भूर्भुवस्वरम् अस्मिन् मण्डले अधिदेवता प्रकृतिदेवता सहितं भगवन्तं शुक्रग्रहं ध्यायामि आवाहयामि स्थापयामि पूजयामि आप्याय सुरमेधुदेवसुरसा भवद्भ्यम् भवावारसरङ्गते अप्समेधोमा प्रवेरन्दर विश्वानभेदता अग्निञ्च विश्वं भवावस्य विश्वभेदति गौरे ममाजलिदार्दक्षद्देकपदे प्रपदे साधुपदे अग्रापदे नमपदे भोगसे सहस्रार्जुनवरणे व्योमन् ओं भवस्वरम् अस्मिन् मण्डले अधिदेवता प्रत्यधिदेवता सहितं सोमग्रहं ध्यायामि आवाहयामि स्थापयामि पूजयामि बृहस्पति उद्वत्स्वाग्ने प्रतिरारिक्येन विट्टा भूर्ते धनं धरेदा भजञ्च प्रगन्धग्रस्तापतरीयमानमन्वादागं धेतेजन्तवेदम् इदं विद्धनुविचक्रमे त्रेधानुदे पदम् तमोढविश्वभागं धरे विष्णोरुणानपदविड्ढो वृद्धपदविड्ढास्तत्रे साविड्ढा चोरजविड्ढा ध्रुवपदविड्ढमधिविड्ढभेत्वाद्भवत्सरम् अस्मिन् मण्डले अधिदेवता प्रत्यधिदेवता सहितं बुधग्रहं ध्यायामि आवाहयामि स्थापयामि पूजयामि बृहस्पते अधियतर्योरहाद्युमद्युपादिगतमर्करेणो यद्वेदयच्चमधर्थ प्रजादरस्मादग्रवणन्दे इन्द्रवरन्ते गमागतो यथादार्याते अपिवत्सरस्य प्रणेदेकमसोदन्मन्नो विभाजन्त देवयस्य यज्ञाः ब्रह्मयज्ञानं प्रथमं वरस्तात्पृथेमतस्सनजोमेन आवः पुत्र्या पपाच्च भिट्टा सरस्यो नमसरस्य विवाहम् अस्मिन् मण्डले अधिदेवता प्रत्यधिदेवता सहितं बृहस्पतिग्रहं ध्यायामि आवाहयामि स्थापयामि पूजयामि तन्नो देवेन भक्तयावो भवन्तु भेदये रघुश्रवन्तुनः प्रजापतेन त्वदेदान्यो विश्वाजातार परिदा बभूव यत्कामाश्चेदुभवस्कन्नो हस्तभयज्ञस्य उपदजोरधीनाम् इमय्यवप्रस्सरमाघधीराङ्गिराभिः संविधानः आत्मामन्द्राकविशस्तावहन्तेन राजनाभिधामानयस्वोद्भवस्सरम् अस्मिन् मण्डले अधिदेवता प्रत्यधिदेवता सहितं शनेश्वरग्रहं ध्यायामि आवाहयामि स्थापयामि पूजयामि दयास्तिद्रावदोदेशदामृतसखा दयाजरिष्ठजामृता आयङ्गो प्रत्यरग्रवेदुलं मादरं पुनरञ्ज प्रयान् स्वः यत्ते देवेन विदुरामन्दरावग्नेवास्वपदत्यम् यन्देदत्यश्याम्यायुधो नमद्धादिनो देव प्रजमध्ये प्रमुक्तः भवस्वरम् अस्मिन् मण्डले अधिदेवता प्रत्यधिदेवता सहितं राहुग्रहं ध्यायामि आवाहयामि
स्थापयामि पूजयामि केदं गन्वन्न केदवेपेशो पर्यावेशते समदद्भिर्जायताः ब्रह्मादेवानां पशवेत्कवीनां निर्विप्राणां महिषो मृगाणां शेनो रुद्राणागस्वजधर्मणा नागं सोम पवित्रमत्ते तुले भन्ने सचित्रचित्रञ्जलेन्द्रवस्यचित्रक्षत्रचित्रसमं चन्द्रं व्रेमुरवेलं बृहन्दन्द्रचन्द्राभिर्गणदेजुवस्वोद्भवस्वराम् अस्मिन् मण्डले अधिदेवता प्रत्यधिदेवता सहितं केतुयोगेवरन्ना यूयं बालस्वस्य सदानः भास्कोस्पदे प्रजननोनये दुलोभिरस्यभिनन्द अजराजस्यामृतपुत्रान्मुजनाजुवस्वास्तु प्रचोदयात् अस्मिन् मण्डले महावास्तुपुरुषं ध्यायामि महावास्तुपुरुषम् आवाहयामि स्थापयामि पूजयामि नमो प्रातपदये नमो गणपतये नमः प्रमदपदये नमस्ते स्तरम्भोदराय एकदन्धाय विघ्नविनाशिने शिवसुधाय श्रीवरदमूर्तये नमो नमः। अस्मिन् चित्रपटे वल्लभाम्बा समेत श्री महागणपतिं ध्यायामि महागणपतिम् आवाहयामि। ओम श्रीं ह्रीं श्रीं कमले कमलालये प्रसीद प्रसीद श्रीं ह्रीं श्रीं महालक्ष्मी नमः। ओम ह्रीं यक्षाय कुबेराय वैश्रवणाय धनधान्याधिपतये धनधान्यसमृद्धिन्ये देवी दावय स्वाहा। भवस्वरम् अस्मिन् चित्रपटे लक्ष्मी कुबेरं ध्यायामि लक्ष्मी कुबेरम् आवाहयामि स्थापयामि पूजयामि। ओम नमः पुनो देवी सरस्वती वाजभिर्भाजने वदे श्रीराममित्रवतु विद्महे हिरण्यगर्भाय धीमहि तन्नो ब्रह्म प्रचोदयात्। भवस्वरामस्मिन् चित्रपटे वाणी ब्रह्माणं ध्यायामि आवाहयामि स्थापयामि पूजयामि। ईशानः सर्वविद्यानां ईश्वरः सर्वभूतानां ब्रह्माधिपतिर्ब्रह्मणो ब्रह्माधिपो मे अर्चनदा शिवो सिंहं ज्ञानदं शान्तरूपिणं श्रीचन्द्रशेखरगुरुं प्रणमामि मुदान्वहम्। भवस्वरामस्मिन् चित्रपटे शिवस्वरूपिणं श्री महास्वामिनं ध्यायामि आवाहयामि। अवागिताभ्यः सर्वाभ्यो देवताभ्यो नमः। आसनार्थम् अक्षतान् समर्पयामि पाद्यं समर्पयामि अर्घ्यं समर्पयामि आचमनीयं समर्पयामि। भोर्भवस्वः शुद्धोदक स्नानं समर्पयामि अनन्तरम् आचमनीयं समर्पयामि। सर्वाभ्यो देवताभ्यो नमः। वस्त्र यज्ञोपवीत उत्तरीय आभरणार्थे अक्षतान् समर्पयामि। दिव्यश्री परिमल दिव्यश्री परिमल गन्धान् धारयामि। हरिद्रा कुङ्कुमं समर्पयामि। पुष्पमालां समर्पयामि पुष्पैः पूजयामि। ओम वरुणाय नमः। ओम प्रजयसे नमः। ओम सुलोभिने नमः। ओम अवाम्बुधये नमः। ओम मकरवाहनाय नमः। ओम जलाधिपतये नमः। ओम वासहस्ताय नमः। ओम तीर्थराजाय नमः। ओम माधवाय नमः। ओम गोविन्दाय नमः। ओम विष्णवे नमः। ओम मधुसूदनाय नमः। ओम त्रिविक्रमाय नमः।
ఓం వామనాయ నమః ఓం శ్రీధరాయ నమః ఓం శ్రీవేదాయ నమః నమః ఓం శ్రీకృష్ణాయ నమః భూమి నీలాసమేధ శ్రీ మహావిష్ణవే నమః ఓం భవాయ దేవాయ నమః ఓం సర్వాయ దేవాయ నమః ఓం ఈశానాయ దేవాయ నమః ఓం పశుపతయే దేవాయ నమః రుద్రాయ దేవాయ నమః ఓం ఉగ్రాయ దేవాయ నమః భీమాయ దేవాయ నమః ఓం మహతే దేవాయ నమః సర్వస్య దేవస్య పత్ని నమః ఓం సర్వస్య దేవస్య పత్ని నమః ఓం ఈశానస్య దేవస్య పత్ని నమః ఓం వసుమతేర్దేవస్య పత్ని నమః రుద్రస్య దేవస్య పత్ని నమః ఓం రుద్రస్య దేవస్య పత్ని నమః ఓం భీమస్య దేవస్య పత్ని నమః ఓం మహతో దేవస్య పత్ని నమః ఓం మహావాస్తు పురుషాయ నమః ఓం ఆదిత్యాయ నమః ఓం అగ్నయే నమః ఓం వసుపతయే నమః ఓం అంగారకాయ నమః ఓం పృథివ్యై నమః ఓం క్షేత్రపాలకాయ నమః ఓం భగవతే శుక్రాయ నమః ఓం ఇంద్రాణ్యై నమః ఓం ఇంద్రాయ నమః ఓం సోమాయ నమః ఓం అభ్యో నమః ఓం గౌర్యై నమః ఓం బుధాయ నమః ఓం విష్ణవే నమః ఓం నారాయణాయ నమః ఓం బృహస్పతయే నమః ఓం ఇంద్రాయ మరుత్వదే నమః ఓం బ్రహ్మణే నమః ఓం శనేశ్వరాయ నమః ఓం ప్రజాపతయే నమః ఓం ధర్మరాజాయ నమః ఓం రాహవే నమః ఓం గవే నమః ఓం నిర్వితయే నమః ఓం కేతభ్యో నమః ఓం బ్రహ్మణే నమః ఓం చిత్రగుప్తాయ నమః ఓం భూమి నీలాసమేధ శ్రీ మహావిష్ణవే నమః వాస్తు పురుషాయ నమః వినాయకాది సమస్త హరిహర దేవతాభ్యో నమః ఓం మహాస్వామినే నమః సమస్త హరిహర దేవతాభ్యో నమః నానావిధ పరిమళ పత్ర పుష్పాణి సమర్పయామి. దేవానాం ధూమోయం ప్రతిగృహ్యతాధోరసిద్ధోర్బంధంధోర్భదయ్యో ఆస్మాన్ ధోర్భజితం ధోర్భయం భయం ధోర్వామహాభ్య సర్వాభ్యో దేవతాభ్యో నమః ధూపమాగ్రాపయామి ఆచమనీయం సమర్పయామి. ఉద్దేశ్య దానవేదో భక్తం నిరితిం మమాం వసోదమస్యమావహ జీవనం జతిశోదిశాం మానోషిజం సేద్యాదవేదో నామ సంపురుషం జగతే అభిప్రదగ్న ఆహి శ్రియా మహాపరిపాదయ. సమాహితాభ్య సర్వాభ్యో దేవతాభ్యో నమః దీపం దర్శయామి ఆచమనీయం సమర్పయామి. ఓం భూర్భువస్సువః తత్సవితుర్భువః సత్యం సత్యేన పరిషంజామి అమృతం భవతో అమృతో వస్తరణమసి స్వాహ. ఓం ప్రాణాయ స్వాహ వామాయ స్వాహ వ్యానాయ స్వాహ ఉదానాయ స్వాహ దమానాయ స్వాహ మే స్వాహ. మధు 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 సమస్త హరిహర దేవతాభ్యో నమః. భక్ష విశేషం అష్టద్రవ్యం నాళికేరగండద్వయం కదలీఫలాని నానావిధఫలాని చ ఏతత్సర్వం అమృతం మహానైవేద్యం నివేదయామి ఆచమనీయం సమర్పయామి. అమృతాభిధానమసే భోద్భవస్సువః భోగీ బలధమాయుక్తం నాగవల్లితలేర్యుతం కర్పూరధోన్నధం యుక్తం తాంబూలం ప్రతిగృహ్యతాం. దేవతాభ్యో నమః కర్పూరతాంబూలం సమర్పయామి సమస్తోపచారాన్ సమర్పయామి. கற்பூரம் எல்லாரும் தரிசனம் பண்ணீங்க நின்னுங்க. ఓం రాజాదిరాజాయ ప్రసక్యసాహినే నమో వయం వై శ్రవణాయ కుర్మహే సమేతాభాంగమకామాయమహ్యం. రామేశ్వరో వై శ్రవణో దధాతో కుబేరాయ వై శ్రవణాయ
महाराजाय नमः सर्वाभ्यो देवताभ्यो नमः सह कुटुम्बस्य अस्मिन् स्थलस्य सकलविधक्षेमाभिवृद्ध्यर्थे कर्पूरनीराजनं दर्शयामि आचमनीयं समर्पयामि दिव्यरक्षां धारयामि ओम हरा புஷ்பம் எடுத்துங்க எல்லாருக்கும் இந்தா இதை அங்கே எடுத்துகிட்டு போங்க எல்லாருக்கும் இந்தா நீங்கள் ரெடி வச்சு ओम योपां पुष्पं वेद पुष्पवान् प्रजावान् वृषभान् भवति चन्द्रबाबापां पुष्पं पुष्पवान् प्रजावान् वृषभान् भवति एवं वेदवान् भवति अग्निर्वापामायतनम् आयतनवान् भवति अग्निरायतनं वेद आयतनवान् भवति आपो वा अग्निरायतनम् आयतनवान् भवति एवं वेद योपामायतनं वेद आयतनवान् भवति वायुर्वापामायतनम् आयतनवान् भवति वायोरायतनं वेद आयतनवान् மணிகண்டம் சொல்லுங்க மணிகண்டம் அங்கே வச்சுட்டோ ரெண்டு செட்டில் இந்த பிரசாதம் செட்டு இருக்கு இல்லையா அவர் தெரியும் செட்டு இல்லை நீங்கள் வந்துடும் महादेवेद विद्महे विप्रपत्नी च धीमहि तन्नो लक्ष्मी प्रचोदयात् भूर्भुवस्वरमस्मिन् स्थले भूमिनीला समेत नरुब्र श्री महाविष्णुं ध्यायामि महाविष्णुम् आवाहयामि महाविष्णवे नमः आसनादि समस्तोपचारान् समर्पयामि ओम अच्युताय नमः ओम अनंताय नमः ओम गोविंदाय नमः ओम केशवाय नमः ओम नारायणाय नमः ओम माधवाय नमः ओम गोविंदाय नमः ओम विष्णवे नमः ओम मधुसूदनाय नमः ओम त्रिविक्रमाय नमः ओम वामनाय नमः ओम श्रीधराय नमः ओम ऋषिकेशाय नमः ओम रत्नाभाय नमः ओम दामोदराय नमः ओम संकर्षणाय नमः ओम वासुदेवाय नमः ओम प्रद्युम्नाय नमः ओम अनिरुद्धाय नमः ओम पुरुषोत्तमाय नमः ओम अतोक्षजाय नमः ओम नारसिंहाय नमः ओम अच्युताय नमः ओम जनार्दनाय नमः ओम उपेन्द्राय नमः ओम हरये नमः ओम श्रीकृष्णाय नमः भूमिनीला समेत श्री महाविष्णवे नमः नानाविध परिमल पत्रपुष्पाणि समर्पयामि ओम आदित्याय च सोमाय मंगलाय बुधाय च गुरुशुक्रशनिभ्यश्च राहवे केतवे नमः अधिदेवता प्रत्यधिदेवता सगिताय आदित्याय नमः ओम अधिदेवता प्रत्यधिदेवता अंगारग्रहाय नमः சார் நீங்க போங்க சுக்கிரன் அப்படியே பிரதட்சணமா சுக்கிரன் வாங்க சுக்கிர தசை தான் வாங்க அதிதேவதா பிரத்யதிதேவதா சகிதாய சுக்கிரகிரகாய நமः ஒரே நிமிஷம்
இந்த ஸ்டேட்டாக அப்படி சுக்ரகிரகாய நமஹ. சோமன் சோமன் சந்திரன் சந்திரன் சந்திரனை கொண்டு வாங்க. அதிதேவதா பிரத்யதிதேவதா சகிதாய சந்திரகிரகாய நமஹ. சார் புதன் புதகிரகாய நமஹ. அதிதேவதா நமஹ. இது வந்துட்டு கிழக்க பார்த்து சனீஸ்வரகிரகாய வாஸ்து அவ்வளோதான். அதிதேவதா பிரத்யதிதேவதா சகிதாய ராகுகிரகாய நமஹ. பிரத்யதிதேவதா சகிதாய கேதுகிரகாய நமஹ. வாஸ்து வாஸ்து கொடுத்துருக்க பாருங்க. இல்லைப்பா கரெக்டில் குழப்பாங்க அந்த வாத்தியார். தேவதா சகிதாய கரெக்டாக தான் வாஸ்து. ஆமாம் வாஸ்து தேவதாப்யோ நமஹ. அது சக்கரம் அரசு தட்டம் பண்ணி அப்படியே இப்படி திருப்போம். கரெக்ட். இப்போ இதே திருப்போம். இது அது திருப்போம். ரைட் வந்துமா வந்துட்டு भगवान् भवते चन्द्रभावां पुष्पं नमो गणपतये नमः प्रपदपतये नमस्ते सर्वभूतराय एकदन्ताय विघ्नविनाशने शुभसुखाय श्रीवरदमूर्तये नमो नमः। श्रीरुद्रश्रमाविश्रमारोग्यवावेधायोभामानं महीयते धान्यं धनं वसुं वहभद्रलाभं सदसंवत्सरं दीर्घमायुः। धान्यं धनं वसं बहभद्रलाभं सदसंवत्सर घमायुः। मङ्गलाय बुधाय च गुरुशक्तिर्केतवे नमः। यो नमः कुमदादिवेन्ममुझानः उदं भविद्र गोपी जनवल्लभारपराय परमपुरुषाय परमात्मने परकर्म मन्त्रयन्त्रौषधात्राणदं वरदं भर विद्योर्मोदय मोदय। ॐ नमो भगवते महासुदर्शनाय धी ज्वालापरीदाय सर्वदक्षावनगर ब्रह्मणे परं ज्योतिषे स्वाहा।
वासुदेवाय धीमहि तन्नो विष्णुः प्रचोदयात् दिव्ये च विद्महे विष्णुपत्नी च धीमहि तन्नो लक्ष्मीः प्रचोदयात् भास्कराय विद्महे महद्युतिकराय धीमहि तन्नो आदित्यः प्रचोदयात्